श्रीक्षोण्यो रमणीयुगम् सुरमणीपुत्रोऽपि वाणीपतिः पौत्रश्चन्द्रशिरोमणिः फणिपतिः शय्यासुराः सेवका ताक्षो यस्य रथो महश्च भवनम् ब्रह्माण्डमाद्यः पुमान् श्रीमद्वेङ्कटभूधरेन्द्ररमण कुर्याद्धरिर्मङ्गलम् यत्तेजो रविकोटिकोटिकिरणान् धिक्कृत्य जेजीयते यस्य श्रीवदनाम्बुजस्य सुषमाराकेन्दुकोटिरपि सौन्दर्यं च मनोभवानपि बहून् कान्तिश्च कादम्बिनी श्रीमद्वेङ्कटभूधरेन्द्ररमण कुर्याद्धरिर्मङ्गलम् नानारत्नकिरीटकुण्डलमुखैर्भूषागणैर्भूषितः श्रीमत्कौस्तुभरत्नभव्यहृदय श्रीवत्ससल्लाञ्छनः विद्युद्वर्णसुवर्णवस्त्ररुचिरो यः शङ्खचक्रादिभिः श्रीमद्वेङ्कटभूधरेन्द्ररमण कुर्याद्धरिर्मङ्गलम् यत्फाले मृगनाभिचारुतिलको नेत्रे अब्जपत्रायते कस्तूरी घनसारकेसरमिलच्छ्रीगन्धसारो द्रवैः गन्धैर्लिप्ततनु सुगन्धसुमनो मालाधरो यः प्रभु श्रीमद्वेङ्कटभूधरेन्द्ररमण कुर्याद्धरिर्मङ्गलम् एतद्दिव्यपदं ममास्ति भुवि तत्सम्पश्यतेत्यादरात् भक्तेभ्यः स्वकरेण दर्शयति यद्दृष्ट्याति सौख्यं गतः एतद्भक्तिमतो महानपि भवाम्भोधिर्नदीति स्पृशन् श्रीमद्वेङ्कटभूधरेन्द्ररमण कुर्याद्धरिर्मङ्गलम् यस्वामी सरसस्तटे विहरतो श्रीस्वामिनाम्नः सदा सौवर्णालयमन्दिरो विधिमुखैर्बर्हिर्मुखैः सेवितः यः शत्रून् हनयन् निजानवति च श्रीभुवराहात्मकः श्रीमद्वेङ्कटभूधरेन्द्ररमण कुर्याद्धरिर्मङ्गलम् यो ब्रह्मादिसुरान् मुनींश्च मनुजान् ब्रह्मोत्सवायागतान् दृष्ट्वा हृष्टमना बभूव बहुशस्तैरर्चितः संस्तुतः तेभ्यो यः प्रददाद्वरान् बहुविधान् लक्ष्मीनिवासो विभु श्रीमद्वेङ्कटभूधरेन्द्ररमण कुर्याद्धरिर्मङ्गलम् यो देवो भुवि वर्तते कलियुगे वैकुण्ठलोकस्थितो भक्तानां परिपालनाय सततं कारुण्यवारानिधिः श्रीशेषाख्यमहीन्द्रमस्तकमणिर्भक्तैकचिन्तामणि श्रीमद्वेङ्कटभूधरेन्द्ररमण कुर्याद्धरिर्मङ्गलम् शेषाद्रिप्रभुमङ्गलाष्टकमिदं तुष्टेन यस्येषितुः प्रीत्यर्थं रचितं रवेशचरणद्वन्द्वैकनिष्ठावता वैवाह्यादिषु भक्रियासु पठितं यैः साधु तेषामपि श्रीमद्वेङ्कटभूधरेन्द्ररमण कुर्याद्धरिर्मङ्गलम्
प्रियाद्धरिर्मङ्गलम् इति श्री वेङ्कटेशमङ्गलाष्टकम्।